नमस्ते प्रिय प्रेक्षक अथ श्रीमदा वेदव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः ध्यानयोगमिति षष्ठतम अध्यायात् समुद्धृतः 11-12 श्लोकौ अहमत्र पठामि। शुचौ देशे प्रतिष्ठाप्य स्थिरमानसमात्मनः नात्युच्छ्रितं नादिनीचं चैलाजिनकुशोत्तरं तत्रैकाग्रं मनः कृत्वा यदचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये। अथ श्लोकस्य पदच्छेदः। शुचौ देशे प्रतिष्ठाप्य स्थिरमानसम् आत्मनः न अत्युच्छ्रितं न अधिनीचं चैलाजिनकुशोत्तरं तत्र एकाग्रं मनः कृत्वा यदचित्तेन्द्रियक्रियः उपविश्य आसने युञ्ज्यात् योगम् आत्मविशुद्धये। अनन्तरम् अन्वयः। शुचौ देशे न अत्युच्छ्रितं न अधिनीचं चैलाजिनकुशोत्तरं स्थिरम् आत्मनः आसनं प्रतिष्ठाप्य तत्र आसने उपविश्य मनः एकाग्रं कृत्वा यदचित्तेन्द्रियक्रियः आत्मविशुद्धये योगं युञ्ज्यात्। अन्ते सारांशश्च। न अत्युच्चे न अधिनीचे च उत्तमदेशं स्वीकृत्य तत्र कुशतृणान् विस्तार्य उपरि कृष्णाजिनचर्म अस्योपरि वस्त्रं च विस्तार्य तत्र स्वमनसः एकाग्रतां कृत्वा इन्द्रियमनसां प्रवृत्तीन् विनियन्त्र्य आत्मविशुद्ध्यर्थं योगम् अनुष्ठीयात् इति अनयोः श्लोकयोः आशयः। धन्यवादः।